ॐ श्री गणेशाय नमः। अतः श्रीशिवमहापुराण सप्तम वायव्य संहिता उत्तरभागे सप्तविंशोऽध्यायः। उपमन्युर्वाच अथाग्निकार्यं वक्ष्यामि कुण्डे वा स्थण्डिलेऽपि वा वेद्यां वा यायसे पात्रे हिन्मये स्नानवे शुभे आधाग्याग्निविधानेन संस्कृत्य च ततः परं तत्राराध्य महादेवं होमकर्म समाचरेत्। कुण्डं द्विहस्तमानं वा हस्तमात्रमथापि वा वृतं वा चतुरस्रं वा कुर्याद्द्विं च मण्डलं कुण्डविस्तारवनिमनं तन्मध्ये अष्टदलाम्बुजं चतुरङ्गगुलमुत्सेधं तस्य द्वयङ्गुलमेव वा पीतस्ते द्विगुणोन्नत्या नाभिमन्तः प्रचक्षते मध्ये च मध्यमाङ्गुल्या मध्यमोत्तमपर्वणो अङ्गुलेः कथ्यते चतुर्विंशतिभिकरः मेखलानां त्रयं वापि द्वयमेकमथापि वा यथा शोभं प्रपूर्वीत शलक्षणमिष्टं मृदा स्थिरम् अश्वत्थपत्रवद्योनिं गजाधारवदेव वा मेखला मध्यतः कुर्यात् पश्चिमे दक्षिणेऽपि वा शोभनामग्निनतः किञ्चित् नाम्नामुन्मीलिकां शनैः अग्रेण कुण्डाभिमुखी किञ्चिदुत्सृजमेखलां नोत्सेधनियमो वेद्या सामार्दि वातसैकपि मण्डलं घोषकृतो येर्मानं पात्रस्य नोदितं कुण्डं च मृण्मयं वेदी मालिं वेद्यो मयाम्बुना प्रक्षाल्य तापयेत्पात्रं प्रोक्षयेदन्यदम्भसा स्वसूत्रोक्तप्रकारेण कुण्डाद्यो विलिखे ततः सम्प्रोक्ष्य कल्पयेद्धर्वे पुष्पैर्वा वहिविष्टरम् अर्चनार्थं च होमार्थं सर्वद्रव्याणि साधयेत् प्रक्षाल्य शालनीयानि प्रोक्षशोधयेत् मणिजं काष्ठजं वाथ श्रोत्रियागारसम्भवम् अन्यं वाभ्यर्हितं वहिं ततः साधारमानयेत् त्रिः प्रदक्षिणमावृत्य कुण्डाद्वैरुपरिक्रमात् वहिबीजं समुच्चार्य त्वादधीताग्निमासने योनिमार्गेण वा तद्वदात्मनः सम्मुखेन वा योनिप्रदेशगः सर्वं कुण्डं कुर्वादिचक्षणः स्वनाभ्यन्तः स्थितः वहिं तद्रन्ध्रा द्विस्फुलिङ्गवत् निर्गत्य पावके वायो लीनं बिम्बाकृतिं स्मरेत् आज्यसंस्कारपर्यन्तं
अवाधानपुरःसरं स्वसूत्रोक्तक्रमात् कुर्यान् मूलमन्त्रेण मन्त्रविता शिवमूर्तिं समभ्यचर्य ततो दक्षिणपार्श्वतः न्यस्य मन्त्रः घृते मुद्रां दर्शयेद्वेणुसंज्ञितां श्रुवो तेजसौ ग्रायो न कांसयायस सैसकौ यज्ञद्वारुमयो वापि स्मार्तो वा शिल्पसम्मतौ पर्णे वा ब्रह्मवीक्षाद्वैर्च छिद्रे मध्य उत्थिते सममृज्य दर्भेस्तौ वौ संताप्य प्रोक्षयेत् पुनः परिशिष्य स्वसूत्रोक्तक्रमेण शिवपूर्वके जुहुयादष्टभिर्बीजैरग्निसंस्कारसिद्धये भ्रूंशुक्रमेणेव पुण्ड्रुद्रुमित्यतः परं बीजानि सप्तानां जीव्यानामनुपूर्वशः त्रिशिखा मध्यमा जीव्या बहुरूपसमाहया तस्या शिखा दक्षिणतो ज्वलन्ती वामतः परा हिरण्या प्रागुदग्जीवा कनका पूर्वतः स्थिता रक्ताग्नेयी नैऋती च कृष्णान्या सुप्रभामता अतिरिक्ता मरुजिव्या स्वनामानुगुणः प्रभा स्वबीजानन्तरं वाच्या स्वाहान्तरश्च यथाक्रमं जीवामन्त्रेस्तु हुत्वाज्यं जीवास्तवेकैकशः क्रमात् रवं हयेति स्वाहेति मध्ये हुत्वाहुतित्रयं सर्पिषा वा समिद्विर्वा परिषेचनमाचरेत् एवं कृते शिवाग्नि स्यात् स्मरे तत्र शिवासनं तत्रावाय यजेदेव मर्दनारीश्वरं शिवं दीपान्तं परिशिष्यात् समिद्वोमं समाचरेत् ताः पालाशे परावापि यज्ञिया द्वादशाङ्गुलः अवक्रा न स्वयं शुष्कः सत्वचो निर्वणा समः दशाङ्गुला वा विहिता कनिष्ठाङ्गुलिसंमिता प्रादेशमात्रा वा लाभे होतव्यः सकलापि दुर्वापत्रसमाकारां चतुरङ्गगुल्मायतां दद्यादाजयाहुतिं पञ्चादन्मक्षप्रमाणतः लाजांस्तथा सर्पपांश्व यवांशेव तिलांस्तथा सर्पिशाक्तानि भक्ष्याणि लेहचोष्याणि सम्भवे दशेवाहुतयस्तत्र पञ्चवात्रित्यं च वा होतव्यशक्तितो दद्यादेकमेवातवाहुतिं समिदाद्वा श्रुवेणाज्यं शुचाशेषात् करेण वा तत्र दिव्येन होतव्यं
तीर्थेनार्षेण वा तथा द्रव्येणेकेन वा लाभे जुहुयात् श्रद्वया पुनः प्रायश्विताय जुहुयान्मन्त्र हित्वा हतु त्रयं ततो होमावशिष्टेन घृतेनापूर्या वैसृचं निधाय पुष्पः तस्याग्रे स्रुवेणाधोमुखेन तां सदर्भेण समाच्छाद्य मूलेनाञ्जलिनोत्थिपः वोषदन्तेन जुहुयाद्वारां तूयवसमिताम् इत्थं पूर्णाहुतिं कृत्वा परिषिञ्चेव पूर्ववत् तत उद्वास्य देवेशं गोपयेतु हुताशनं तमप्युद्वास्य वानाभो यजेत्सन्धाय नित्यशः अथवा वहिमानीय शिवशास्त्रोक्तवतर्मना वागीशीगर्भसम्भूतं संस्कृत्य विधिवद्यजेत् अन्वाधानं पुनः कृत्वा परिधीन परिधाय च पात्राणि द्वन्द्वरूपेण निक्षिप्येष्टवा शिवं ततः संशोध्य प्रोक्षणीपात्रं प्रोक्षयतानि स दम्भसा प्रणीता पात्रमैशान्यां विन्यस्यापूरितं जले आज्यसंस्कारपर्यन्तं कृत्वा संशोधे श्रुकश्रुवो गर्भाधानं पुंसवनं सीमन्तो नयनं ततः कृत्वा पृथक् पृथक् भूत्वा जातमग्निं विचिन्तयेत् त्रिपादं सप्तहस्तं च चतुर्लिङ्गं द्विशीर्षकं मधुपिङ्गं त्रिनयनं सकपर्द्वेन्दुशेखरं रक्तं रक्ताम्बरालेपं माध्यभूषणभूषितं सर्वलक्षणसम्पन्नं सोपवीतं त्रिमेखलं शक्तिमन्तं श्रुकश्रुवो च दधानं दक्षिणे करे तोमरं तालवृन्तं च घृतपात्रं तथेतरे जातं ध्यात वैवमाकारं जात कर्म समाचरेत् नानापनयनं कृत्वा ततः संशोध्ये सूतकं शिवाग्निरुचिनामस्य कृत्वा हुतिपुरःसरं पित्रो विसर्जनं कृत्वा चोलोपनयनादिकम् आपत्योर्यामावसानान्तं कृत्वा संस्कारमस्य तु आज्यधारादिहोहं च कृत्वा स्विष्टकृतं ततः रमित्यनेन बीजेन विरिषिचेत्ततः परं ब्रह्मविष्णुशिवेशानां लोकेशानां तथैव च तदस्त्राणां च परितः कृत्वा पूजां यथाक्रमं धूपदीपादिसिद्ध्यर्थं वहिमुदधृत्य कृत्यवित साधयित्वाज्यपूर्वाणि द्रव्याणि पुनरेव च कल्पयित्वा सनम्बहौ तत्रावाय यथा पुरा सम्पूज्य देवं देवीं च ततः पूर्णात्माचरेत् अथवा
स्वाश्रमोक्तं तु वही कर्म शिवार्पणम् उद्वा शिवाशमीकुर्यान् च तत्रापरो विधि शिवाग्नेर्भस्मसङ्ग्राहम् अग्निहोत्रोद्वं तु वा विवाहाग्निभवं वापि पद्मनं शुचिसुगन्धि च कपिलायाः शकृच्छस्तं गृहीतं गगने पतत् न क्लिन्नं नातिकठिनं न दुर्गन्धं न शोषितम् उपयर्धः परित्यज्य गृहीयात पतितं यदि पिण्डीकृत्य शिवाग्न्यादो तच्छिपेन मूलमन्त्रतः अपक्वमतिपक्वं च सन्त्यज्य भसितं सितम् आदाय वा सामालोड्य भस्माधारे विनिक्षिपेत् तेजसं दारवं वापि मृन्मयं शैलमेव च अन्यद्वा शोभनं शुद्धं भस्माधारं प्रकल्पयेत् समे देशे शुभे शुद्धे धनवद्भस्म निक्षिपेत् प्रस्थितो भस्म गृहीयात् स्वयं चानुचरोऽपि वा न चायुक्तकरे दद्वा नैवाशुचितले क्षिपेत् न संस्पृशेव नीचाग्ने नोर्पेक्षेत न लघ्ययेत् तस्मादशीतमादाय विनियुञ्जीत मन्त्रतः कालेषु उक्तेषु नान्यत्र नायोग्येभ्यः प्रदापयेत् भस्मसङ्ग्रहणं कुर्या देवेनोद्वासिते सति उद्वासने कृते यस्मात् चण्डभस्म प्रजायते अग्निकार्ये कृते पञ्चवात् शिवशास्त्रोक्तमार्गतः सूत्रोक्तप्रकाराद्या बलिकर्म समाचरेत् अथ विद्यासनं न्यस्य सुप्रलिप्ते तु मण्डले विद्याकोशं प्रतिष्ठाप्य यजेत् पुष्पादिभिः क्रमात् विद्यायाः पुरतः कृत्वा गुरोरपि च मण्डलं तत्रासनवरं कृत्वा पुष्पाद्वैर्गुरुमर्चयेत् ततो नु पूजयेत् पूज्यान् भोजयेत् च बुभुक्षितान् ततः स्वयं च भुञ्जित शूद्रमनं यथा सुखं निवेदितं च वा देवे तच्छेषं चात्मशुद्धये श्रद्धानो न लोभेन चण्डाय च समर्पितं गन्धमाल्यादि यद्वान् यत्राप्येष समो विधि न तु तत्र शिवोऽस्मीति बुद्धिं कुर्याद्विचक्षणः मुखत्वाचं मे शिवं ध्यात्वा हृदये मूलमुच्चरेत् कालशेषं नयेद्योगे शिवशास्त्रकथादिभिः रात्रो व्यतीते पूर्वांशं कृत्वा पूजां मनोहरं शिवयोः शयनं त्वेकं कल्पयेदतिशोभनं भक्ष्यभोज्याम्बरालेप पुष्पमालादिकं तथा मनसा कर्मणा वापि कृत्वा सर्वं मनोहरं
ततो देवस्य देव्याश्व आदमूले शुचि स्वपेत् गृहस्थो भार्यया सार्धं तदन्येऽपि तु केवलः प्रत्यूष समयं बुद्ध्वा मन्त्रमाद्यमुदीरयेत् प्रणम्य मनसा देवं साम्बं सगणमव्ययं देशकालोचितं कृत्वा शोचाद्यमपि शक्तितः शङ्खादीनीनदैर्दिव्यैर्देवं देवीं च बोधयेत् ततस्तमयो निद्रे पुष्पैरतिसुगन्धिभिः निर्वर्त्य शिवयोः पूजां प्रारभेत पुरोदितम् इति श्रीमहापुराणे सप्तयां वायव्यसंहितायाम् उत्तरभागे अग्निकार्यवर्णनं सप्तविंशोऽध्यायः। ॐ नमः शिवाय। शिवजी सदा सहाय। ॐ नमः शिवाय। गुरुजी सदा सहाय।